कुतस्तौ जातौ कतमसो अर्धकस्माल्लोकाकतमस्या पृथिव्या वत्सौ विराजस्तरिरादेताम् धौत्वा पृच्छाविगतरेण दुग्धा यो अक्रन्दत्सलिलम् महित्वा योनिम् कृत्वा त्रिभुजम् सजानः वत्सः कामदुघो विराजस्य गुहा चक्रे तम्बः पराजैः यानित्रीणि विभिषन्तिलेखाम् चतुर्थम् निरग्निवाचम् ब्रह्मेण्यात्तपसा विमर्शन्यस्मिन्नेकम् युज्यते यस्मिन्नेकम् बृहतः परिलामानिषष्ठात्पञ्चाधिनिर्मिता बृहद्बृहत्या निर्मितम् कुतोऽधिबृहदीरिता बृहती परिमात्रा या मातुर्मात्राधिनिर्मिता मायाः यज्ञे मायायाः मायाया मातले परि वैश्वादरस्य प्रतिमोपरिद्यौर्या भन्द्रोदशीव बाधेन अग्निः ततः षष्ठादामुतोः यन्तिस्तो वा उदितौ यन्त्यभि षष्ठमन्नाः षट्वाः पृच्छा परिषदः कस्य पेवेद्वङ्गियुक्तम् यो युक्षेयोज्ञम् च विराजमाहुर्ब्रह्मणः पितरम् तान्नो विधेयतिथा सखिभ्यः याम् प्रच्युतामनोयज्ञा प्रच्यवन्तमुपतिष्ठम् तमुपतिष्ठमाना यस्याः व्रते प्रथमे यक्षवेदधिता विराजेषः परदेव्योः मन् अपप्राणेति प्राणेन प्राणतीनाम् विराट् स्वराजमभ्येति पश्चात् विश्वम् मृशन्तिः मभिरो माम् विराजम् पश्यन्ते पश्यन्तेनाम् को विराजोः विदुरक्तम् प्रवेद करतोऽङ्कौ कल्पवस्याः क्रमान् को अस्याः कतिधा विदुग्धान् को अस्याधाम कतिधाव्यष्टेः इयमेव राजा प्रथमाव्योच्छदास्तितराधदरति प्रविष्टा महान्तो अस्याम् महिमानो अन्तर्वधोर्जीगायनवगजित्रे छन्दः पक्षे उषधा देवीशाने समानयो निमनुसञ्चरेत् सूर्यपत्री सञ्चरतः प्रजानती केतुमतिः अजने भूरिरेतसा ऋतस्य पन्था मनो तिस्रागुस्त्रयोः घर्मानुरेतागोः प्रजावेकाजम् मत्योर्जवेकाः राष्ट्रवेकाः रक्षति देवयूनाम् अग्निशो महावदधुर्जातुरीजातीर्यज्ञस्य पक्षावृषयः कल्पयन्तः गायत्रीम् त्रिष्टुभम् जगदीमनुष्टुभम् बृहदर्गेयजमानाय सराभरन्ति पञ्चव्यस्तेनपञ्चरोहाकाम् पञ्चनाम् नियमितवोपञ्च पञ्चदश पञ्चदशेन क्लुप्तास्तादेकमूर्ध्वीरभिलोकमेकम् षड्जाता भूताः प्रथमजर्दश षडुदामाषडहम्बहन्ति षड्योगम् श्रीरमनुदाम सामषडाः हृद्यावाः पृथिवीषडुर्वेः षडाहुश्चेतान् षडो मास उष्णानुतन्नोः ब्रोतरजयोतिरिक्तः सप्तसो वर्णा कवचो निषेतुः सप्तच्छन्दाम् षडो सप्तदीक्षाः सप्त होमाः समिधोः सप्तमधोनिसप्तर्दवोः सप्त सप्ताज्याः नेपलीभूतमाः यन्ताः सप्त गृद्रा इति शुश्रुमा वयम् सप्तच्छन्दाहम् त्रिजनुत्तराण्यन्यो अन्यस्मिन्नध्यार्पीतानि कथम् स्तोमा प्रतिष्ठन्ति तेषु तानि स्तोमेषु कथमार्पीतानि कथम् गाहायज्ञे निमृतम् याप कथम् द्रष्टम् पञ्चदशेन कल्पते त्रयस्त्रिंशेन जगति कथमनुष्टुः कथमेकविंशः अष्टजाता भूता प्रथमजर्दस्याष्टेन्द्रतिजो दैव्याये अष्टयो निरनीतिरष्टपुत्राष्टमित्रात्रिमभिगम्यमेति इत्थम् श्रेजो मन्यमाने तमागमम् युष्माकम् सख्ये अहमस्मि सेवा
समारजम् आक्रतोरस्ति वः शिवः समः सर्वा सञ्चरति प्रजानम् अष्टेन्द्रस्य दशयमस्येषीणाम् सप्त सप्त यथा अपो मानुष्यानोषधेस्तामुपञ्चानुषे केवलीन्द्राय दुले दृष्टिर्वदम् पीयूषम् प्रथयम् दुहाराम् अथा तत्पयश्चतुरश्चतुर्धा देवान्मानुष्यासूरातर्षेर कौरवोत्तरे करिणेक्यमुदामका आशिताः यक्षम् पृथिव्यामे कवृदे कर्तुःकतमोनुसः एको गौरेकरे कर्षिरे कन्धामेः कदाभिषाः यक्षम् पृथिव्यामे कवृदे कर्तुम् नातिरिच्यते विराड्वा इदमग्रयाधीत्तस्याः जातानाः सर्वमविभेदिदमे वेदम् भविष्यति सोदक्रामत्सादारिहवद्येन्यक्रामत् सोदक्रामत्साह मनीलेन्यक्रामत् यन्त्यस्य देवादेवहोदिम् प्रियो देवानाम् भारतीयदेवम् वेद सोदक्रामत्सा दक्षिणाग्रोऽन्यक्रामत् यज्ञर्गो दक्षिणीयो वासतेजो भवधियदेवम् वेद सोदक्रामत्सा सभायान्यक्रामत् यन्त्यस्य सभाम् सभ्यो भवधियदेवम् वेद सोदक्रामत्सा समीतोऽन्यक्रामत् यन्त्यस्य समीतिम् सामित्यो भवधियदेवम् वेद सोदक्रामत्सा मन्त्रणेऽन्यक्रामत् यन्त्यस्यामन्त्रणमामन्त्रणीयो भवधियदेवम् वेद सोदक्रामत्सान्तरिक्षे चतुर्धा निक्रान्ता तिष्ठत् ताम् देव मनुष्याः ब्रुवन्निजमेव तद्वेदय उभजीवे वेमामुपर्पयामः इति तामुपाद्वयम् सा ऊर्जयेः स्वधरेः सूर्दयेः राहपत्येः तस्या इन्द्रो वत्साभिर्गायत्र्यभिधान्यप्रबोधाः बृहच्चन्दरम् जग्नोस्तनामास्ताहम् यज्ञायज्ञम् च वामदेव्यम् जग्नो ओषधीरेव रथन्तरेण देवादुग्रन्दतो बृहता अपो वामदेव्येन यज्ञै यज्ञायज्ञेन ओषधीरेवास्मैरथन्दरम् दुर्भेव्यतो बृहत् अपो वामदेव्यै यज्ञै यज्ञायज्ञयज्ञदेवम् वेद सोदक्रामत्सा वनस्पतीनागच्छत्ताम् वनस्पतयो नृत सा संवत्सरे समभवत् तस्माद्वनस्पतीनाम् संवत्सरे लग्नमपि रोहति विश्यते स्याप्रीयो भ्रातृव्योजदेवम् वेद सोदक्रामत्सा पित्रेणागच्छत्ताम् वितरोग्नदयसामासि समभवत् तस्मात् पितृभ्यो मास्युपमास्यन्दतधिप्रपितृयाणम् पन्थाम् जानादिजदेवम् वेद सोदक्रामत्सा देवानागच्छत्ताम् देवाग्नदयसार्धमासे समभवत् तस्माद्देवेभ्योऽर्धमासे वषट्कुर्वन्ति प्रदेवजानम् पन्थाहम् जानातिजदेवम् वेद सोदक्रामत्सा मनुष्यागच्छत्ताम् मनुष्याग्नदयसा सद्यः समभवत् तस्माहम् मनुष्ये ब्रवयन्ति मास्य गृहे हरन्ति यदेवम् वेद सोदक्रामत्सासूरानागच्छत्तामसूरा उपाह्वयम् रमायजेति तस्याः विरोचनष्टार्हाजर्वत्साधीनयस्पात्रम् पात्रम् ताम् विमोर्धान्योदोक्ताम् मायामेवाधोद ताम् मायामसूरा उपजीवन्त्युमदीवलीयो भवदेवम् वेद सोदक्रामत्सा मित्रेणागच्छत्ताम् वितर उपाह्वयम् तस्वधयेहीति तस्याः यमो राजा वत्सादीन्द्रजलपात्रम् पात्रम् तामन्तकोमार्जवोधोक्ताम्
कस्तम प्रवेद कबुतंजी
अस्यादतः कलशस्व मेधानो अक्षीणः ब्रह्मासु मेधास्वस्मिन्मदेत सतौ प्रवेद सौतौ चेकेतयामस्यास्तनौ सहस्रधारावक्षीतौ ऊर्जम् दुहाते अनवस्फुरन्तौ हिङ्करिक्षतीर्गतीवरोधावुच्चैर्घोषाभ्येदिनाम् व्रतम् त्रीन् धर्मानभिवाहवसानामिमातिमायुम्भजते पयोभिः यामाभिहीनामुपसेदन्त्यावर्षात्परावृषभारे स्वराजाः ते वर्षन्ति ते वर्षयन्ति तद्विते काममोज्जमावाः स्तनयत्नस्ते वाक्प्रजापते विषाषष्टम् गिर्वसिभोम्यामधि अग्नेर्माता मधुकषाहिजज्ञे मरुताः मुद्रारप्तिः यदाप्रातः सवने अश्विनोर्भवति प्रियः एवा मे अश्विनावर्ज आत्मनि धृताम् यथा सोमो विरेन्द्राज्ञोर्भवति प्रियः एवा म इन्द्राग्निवर्ज आत्मनि धृताम् यथा सोमस्तृतीरे सवर्णगुणाम् भवति प्रियः एवामद्भवो वर्च आत्मनि ध्रियताम् मधुजनिवंशील पयस्मानग्नागमन्तम् मासम् सृजवर्चधा सम्माग्नेवर्च सासृजसम् प्रजजा समायूषा विद्युर्मे अस्य देवा इन्द्रो विद्यात् सह ऋषिभिः यथा मधु मधुकृतः सम्भरन्ति मथावधि एवा मे अश्विनावर्ज आत्मनि ध्रियताम् यथा मक्षा इदम् मधु जञ्जन्ति मथावधि एवा मे अश्विनावर्जस्तेजोबलमोजश्च ध्रियताम् यद्गिरिषु पर्वतेषु गो अश्वश्वेषु जन्मधु सुरायाम् शिक्ष्यमानायाम् यत्र मधुकर्मणि अश्विनासारखेण वा मधुनान्तम् शुभस्मनि यथा वर्चस्वतीम् वाच मावनाधिजनाम् अनु स्तनयत्वस्ते वाक्प्रजापते विषासुष्मम् क्षिपसि भूम्याहम् धिरि ताम् वशभवीवन्ति सर्वे तेनोशेषमूर्जम् विपर्ति पृथिवीदण्डोऽन्तरिक्षम् गर्भोद्योः कषाः विद्युत्प्रकशो हिरण्यनोः बिन्दुः यो वैकषाः याः सप्तमधो निवेदमधूमान् भवति ब्राह्मणश्च राजराजेतुश्चांश्च व्रीहिश्च नमश्च मधुसप्तमान् मधूमान् भवति मधुमदस्याहार्यम् भवति मधुमतो लोकाञ्जति जडेवम् वेद यद्येन्द्रेस्तनजति प्रजापतिरेव तत्प्रजाभ्यः प्रादुर्भवति तस्मात् प्राचीनोपवीतस्तिष्ठे प्रजापते नो माबुध्यस्ते अन्वेनम् प्रजा अनुप्रजापतिर्बुध्यते जडेवम् वेद सपत्रहनमिषभम् घृतेन कामम् शिक्षाविषविषाज्येन नीते सपत्नान्मम पादरक्तमविष्णोतो महता वीर्येण यन्मे मनसो न प्रियम् न चक्षुषो यन्मे भक्तिनाभिनन्दति तद्दुष्वप्नम् प्रति मुञ्चामि सपत्ने कामम् स्तुत्तोदहम् भीतेयम् दुष्वप्नम् कामदुरितम् च कामाप्रजस्कामस्मरतामवर्त्यम् उग्रजीशाः न प्रतिमुञ्चतस्मिन्यो अस्मभ्यमम् घोरणादिचित्सात् नुदस्व कामणुदस्व कामावर्त्यम् यन्तुममाय सपत्राः तेषाम् नृत्तानामधमांशग्ने वास्तुर्दहत्वम् सा ते कामदुषिराधेनुरुच्यते कामाहुर्वादम् कवयो विराजम् पशवो जीवनमृणक्तो कामस्येन्द्रस्य वरुणस्य राज्ञो विष्णोर्बलेन सवितः समेन अग्नेर्होत्रेण प्रणोदे सपत्राञ्छम्बीवनामुदयेतुधीराः अध्यक्षो वाजीव काम उग्रकृणोतु मह्यमसपत्रमेव
विश्वे देवा मम नाथम् भवन्तु सर्वे देवाः वरमायन्तु महिमाम् यदवाज्यम् यदवज्जुषाणाः कामज्येष्ठादिहमादयध्वम् कृण्वन्तो मह्यमसपत्नमेव इन्द्राग्नेयामसरथम् यभोत्तारे सपत्नान्नम पादयातः तेषाम् बन्धानामधर्मतमांशग्नेवास्तोऽन्यनुनिर्दहत्वम् जहित्वम् काममाये सपत्नाः अन्धातमांशवपादयिनाय मिलिन्द्रियारसास्तन्तु सर्वे माये दीर्षुकतमच्चनाः अवधिकामो ममाये सपत्नाः उरुल्लोकमकरन्मन्यमेधकम् मह्यम् नवन्ताम् प्रतिषष्टतस्रो मह्यम् चतुर्वीर्घृतमावहन्तो ते धराम् च प्रप्लवन्ताम् छिन्नानौरीमबन्धनात् नशायकप्रणुक्तानाम् पुनरस्ति निवर्तनम् आज्ञयमहिन्द्रो यवः सोमो यवाः यवयावाः नो देवायाः वयन्त्रेण असर्ववीरश्चरतः प्रणुक्तो मित्राणाम् परिवर्या उत पृथिव्यावस्यम् विद्युत उग्रो देवः प्रमृणत्सपत्नाय च्युतादेयम् बृहत्यच्युदार विद्युद्विभक्तिस्तयित्रोंश्चर्वान् उद्यन्नादित्यो द्रवीणेन तेजधानीते सपत्नान्नुदताम् मे सहस्वान् यत्ते कामधर्मद्रिवलोदबुद्धब्रह्मकर्मविदमनतिव्याध्यम् कृतम् तेन सपत्नान् परिवृङ्घ्येव परिवेनान् प्राणः पशवो जीवनमृणतो येन देवासूरान् प्राणोदन्तयेन्द्रोदस्योरथमन्दमोदिनाय तेन त्वम् काममये सपत्नास्तानस्माल्लोकात् प्रणोदस्वदूरम् यदा देवासूरान् प्राणोदन्तयथेन्द्रोदस्योरथमन्दमोदबाधे तथा त्वम् काममये सपत्नास्तानस्माल्लोकात् प्रणोदस्वदूरम् कामो यज्ञे प्रथमो हीनम् देवाहावह्मितरो न वर्ज्याः तदस्तमसिज्जायाहम् विश्वाः महांस्तस्मै देकामनमयित्रेणोमि यावतीन्यावाः पृथिवीरायण्णा यावदापश्यष्य गुर्यावदग्निः ततस्तमसिज्जायाहम् विश्वाः महांस्तस्मै देकामनमयित्रेणोमि यावदेर्दिशः प्रदिशो विधुः चेर्यावदीराशाभिचक्षणादिवः ततस्तमसिज्जायाहम् विश्वाः महांस्तस्मै देकामनमयित्रेणोमि यावतेर्भृङ्गाः जन्तः करुणो यावतेर्वगाः वृक्षसर्गो बभूव ततस्तमसिज्जायाहम् विश्वाः महांस्तस्मै देकामनमयित्रेणोमि ज्यायाहम् निमिषतो विनिष्ठतो ज्यायाहम् समुद्रादधिकामन्यो ततस्तमसिज्जायाहम् विश्वाः महांस्तस्मै देकामनमयित्रेणोमि न मे वातश्च न काममाप्नोति नाग्निस्सौर्यो नोत चन्द्रमाः तदस्तमसिज्जायाहम् विश्वाः महांस्तस्मै देकामनमयित्रेणोमि यास्ते शिवास्तन्वः कामभद्रायाभिः सत्यम् भारतयन्त्रेणीशे ताभिष्टमस्मान्नाभिसंवेशस्वान्यत्र पापेरपवेशयाधिनाः उपमिताहम् प्रतिमितामथोः परिमिताः मुता शालाय विश्ववाराय लब्धानि विश्रेतामसि यत्ते लब्धम् विश्ववारे पाचोः ग्रन्थिश्च यक्तरः बृहस्पतिरिवाहम् बलम् वाचा विश्रंसयामि तत् आययाम संवर्हग्रन्थिंश्च कारते दृढान् परोऽंसि विद्वांसस्ते वेन्द्रेण विदृतामसि वंशानाम् तेलहनानाम् प्राणाहस्य तृणस्य च पक्षाणाम् विश्ववारे ते लब्धानि विचरितामसि स
संसंशाणाम् बलदानाम् वैकुञ्जल्यस्य च इदम् मानस्य पत्याः नग्नानि विचरतावते यानि तेऽन्तश्चित्यान्या वेदूर्ण्यादयकम् प्रदेतानि च तावति शिवा मानस्य पत्रेण उद्धीता तं वे भवा हविर्दानमग्निशालम् पत्नीनाम् सदानम् सदा सदो देवानामसि ते विशाले अक्षोपापशंवितम् सहस्राक्षम् विशोभति अवरद्धमभीतम् ब्रह्मणा विचृतामसि यस्त्वाजाले प्रतिगृह्णाति येन चासि पिता त्वम् उभौ मानस्य पत्नितौ जीवताम् जनदष्टि अमुत्रैः नमागच्छता दृढानद्धा परिष्कृता यस्यास्ते विचृतामस्यङ्गमङ्गम् परस्परः यस्त्वाजाले निमाय सङ्गभागमनस्पतिः प्रजायै चक्रे त्वाशाले परमेष्ठे प्रजापतिः नमस्तस्यै नमो दात्रे शालापदये चर्णिणः नमोऽग्नये प्रचलते पुरुषाय च नमः गोभ्यो अश्वेभ्यो नमो यच्छालायाम् विजायते विजाहवतिम् प्रजापतिनिधे पाशाम् श्रदामधि अग्निमन्तश्चादयति पुरुषान् पशुभिः सह विजाहवति प्रजापतिनिधे पाशाम् श्रदामधि अन्तराद्याम् च पृथिवीम् जयद्यस्ते रसानाम् प्रति गृह्णामि तनिमा यदन्तरिक्षम् रजसो विमानम् तत्कृम् वेहमुदरम् सेवधिभ्याः विरेशानाम् प्रति गृह्णामि तस्मै ऊर्जस्वदीपयस्वदीर्थिव्याम् निमेता पिता विश्वान्नम् बिभ्रति शाले मायिम् से प्रति गृह्णतः तृणैरावृतापलताम् वसाः नारात्रिः वशाला जगतो निवेशरि पिता पृथिव्याम् निष्कसि हस्तिनीव पद्मतिः इतस्य ते निवेताम्यपि लब्धमवोर्नुवन् वरुणेन समुज्ञिताम् मित्रः प्रातर्विद्यतौ ब्रह्मणाशालाम् निमेताम् धनिभिर्निमेताम् मिताम् इन्द्राग्ने रक्षताम् शालाममृतौ सौम्यम् सदा कुलायेधि कुलायम् कोशे कोशः समुज्ञितः तत्र मर्तो विजायस्माद्विष्णम् प्रजायते याद्विपक्षा चतुष्पक्षा षट्पक्षायानि मीयते अष्टापक्षाम् दशपक्षाम् शालाम् मानस्य पत्नीमन्यर्भनिवासरे प्रतीतीम् त्वा प्रतीते शाले प्रेम्यहिंसते अग्निर्या आन्तरापश्चर्दस्य प्रथमात्मा इमाप्रभराङ्गयक्ष्मायक्ष्मनाशरेः दृढानुमप्रदीनाम् यमृतेरसहाग्निना मानः पाशम् प्रदीपतो गुरुर्भारो लघुर्भव वधूमीमत्ताशाले यत्र कामम् भरामसि प्राच्याः दिशश्चालाया नमो महिम्ने स्वाहा देवेभ्य स्वाह्येभ्यः दक्षिणाया दिशश्चालाया नमो महिम्ने स्वाहा देवेभ्य स्वाह्येभ्यः प्रतीच्याः दिशश्चालाया नमो महिम्ने स्वाहा देवेभ्य स्वाह्येभ्यः उदीच्या दिशश्चालाः जानमो महिम्ने स्वाहा देवेभ्य स्वाह्येभ्यः ध्रुवायाः दिशश्चालाः जानमो महिम्ने स्वाहा देवेभ्य स्वाह्येभ्यः ऊर्ध्वायाः दिशश्चालाः जानमो महिम्ने स्वाहा देवेभ्य स्वाह्येभ्यः दिशो दिशश्चालाः जानमो महिम्ने स्वाहा स्वाह्येभ्यः सहस्रस्तेषदयस्मान् विश्वाः रूपाणि वक्षणाः सुबिभ्रत् भद्रम् दात्रे यजमानाय शिक्षम् वार्षस्पत्यपुस्त्रियस्तन्तु मातान् अपायो अग्रे प्रतिमा बभूव प्रभोः सर्वस्मै पृथिवीव देवी
पिता वत्सानां पतेरज्ञानां साहस्ते कोशे अपेन कृणोतु पुमानन्तर्वान् स्थवेरपयस्वान्वसवक्कबन्धवृषभोऽपि भरति तविन्द्राय पतिभिर्देवदाने हुतमग्निर्वाहतु जातवेदाः पिता वत्सानां पतेरज्ञानामसो पितामहताम् गर्गराणाम् वत्सो जरायुर्जुग्नेयोष आमिक्षागतम् तद्वस्त्यलेदाः देवानाम् भागवोपनाहयेषोपाम् सपोषधीनाम् घृतस्य सोमस्य भक्षमावृणीत शक्रो बृहन्नद्रीरभवद्यच्छरीरम् सोमेन पूर्णम् कलशम् विभर्षितष्टाः रूपाणाम् जरिता पशूनाम् शिवास्ते सन्त प्रजग्रादिकयादिमान्यास्मभ्यम् स्वधिते यच्छलामो आज्यम् विभर्ति कृतमस्य रेतः साहस्रकोषष्टमो यज्ञमाहो इन्द्रस्य रूपमृषभोपसारणस्तो अस्मान्देवाशिवैतो दत्तः इन्द्रस्योजो वरुणस्य बाहो अश्विनौरन्धौ मरुदाः विजम् खरुत बृहस्पतिम् संभृतमेतमाहुर्ये धीराः कवयो देवनीषिणः दैवीर्विषप्रयस्मानादनोमिन्द्रम् ताम् सहस्वन्तमाहो सहस्रम् तदेकमुखादिरादिरो ब्राह्मणर्षभवाः जुहोति बृहस्पतिस्य पिता देवयोः दधोत्तष्टुर्वाजोः पर्यात्मतादृतः अन्तरिक्षे मनसात्वा जुहोमि बलिष्ठे द्यावाः पृथिवी उभेस्ताः इन्द्र इव देवेष्वेति दिवावर्तते तस्य ऋषभस्याङ्गानि ब्रह्मादम् भद्रयाः पार्श्वेयास्तामनो मत्या भगस्यास्तामनो वृजौ अष्टीवन्ताः वब्रवीन्मित्रो मैतौ केवलाभिति वसदाधीरादित्यानाम् श्रोणी आस्ताम् बृहस्पतेः पुच्छम् वातस्य देवस्य तेन दोषधीः गुदाः आसंसिनि बाल्याः सूर्याभ्रुवन् उत्थातुरब्रुवन् मदर्षभम् जलगन् क्रोडाधेज्यामि शंसस्य होमस्य कलशोः धृतः देवाः सङ्गत्य सर्वर्षभम् जगल्पयन् ते गुष्ठीकाः सरमाहारे पूर्मेभ्यो अदृशभान् ओमध्यमस्य कीटेभ्यश्ववर्तेभ्यो अधारयन् शृङ्गाभ्यामि लक्षर्षत्यवर्तिम् हन्ति चक्षुषा शृणोति भद्रम् कर्णाभ्याम् गवाम् जप्रतिरज्ञः शतराजम् सजनन्दुन्वन्त्यग्नजाः जिन्वन्ति श्वेतम् देवायो ब्राह्मणर्षभवाः जुहोति ब्राह्मणेभ्य ऋषभम् दत्त्वा वरीरशृणुते मनाः पुष्टिम् सो अज्ञानाम् स्वेगोष्ठेव पश्यते गावः सन्त प्रजाः सन्ततोऽस्तु तनो बलम् तत्सर्वे मनोमन्यन्ताम् देवार्षभदायिने अयम् विमानारीन्द्रनिद्रजिन्द्रादुचेतने अयम् धेनुम् सुदुधाम् नित्यवत्सरम् न सन्दुहाम् विपश्चितम् परो दिवः विषङ्गरूपो न भो वा जोधा ऐन्द्रश्चस्म विश्वरूपो नागम् आयुरस्मभ्यम् दशप्रजाम् च राजश्च कोशै अभिनस्तजताम् उपेहोपवञ्चनास्तिम् गोष्ठमुपवञ्चनः उपर्षभस्य तमुपेयम् गतव वीर्यम् एतम् भोजुवाहनम् प्रति तद्भोत्रतेन क्रीडन्ति शरतवशाम्बर बाणोहादिष्टजनुषाः सुभागा राजश्च कोशैरभिरस्तद्वान् यैतमारभस्व सुकृताम् लोकमपि गच्छतु प्रजानन् तीर्त्वातमाम् शिवबुधा महान् यजोरागमात्रपदाम् तृतीयम्
इन्द्राय भागम् परित्वालयाम् यस्मिन् यज्ञे यजमानाय सूर्यम् येनोद्धृतान्यरुतान्द्रभस्तानागतो यजमानशरीराः प्रपदोगानिग्धिश्चरितम् यश्च शुद्धैः शफैराक्रमताम् प्रजानन् तेर्त्वा तमाहम् शिवबुधा विपश्यन् न जो नाकमाक्रमताम् तृतीयम् अनर्चश्यामेन त्वचर्वेताम् वेशस्तर्यतामर्वादिरामाभिवंसाः मावेन्द्रोः पर्वतकल्पजैनम् तृतीयेनाके अधिविश्रयैनम् विचाकुम्भे मध्यग्नौ श्रयाम् व्यासिम् चोदकमवधेह्येनम् पर्यादत्ताग्निराशमितान श्रुतो गच्छतु सुकृतायत्र लोकः पुत्रास्तप्ताच्चरोदम् तृतीयम् अग्नेरग्निरम् बभोविधज्योतिष्मन्तमभिलोकम् जनयितम् अजो अग्निरजमुज्योतिराहुरजम् देवता ब्रह्मणे देवाह अजस्तमाम् शपहन्ति दूरमस्मिल्लोके षद्दधानेन दत्तः पञ्चभूतनः पञ्चधा विक्रमदामाक्रंशमानस्त्रीणि ज्योतींषि वीराणाम् सुकृताम् देहि मध्यम् तृतीयेनाके अधिमिश्रजस्व अजारोह सुकृताम् यत्र लोकश्च लभोदत्तोति दुर्गान्येषः पञ्चोदरो ब्रह्मणे दीयमानस्तदातारम् तृप्त्या तर्पयाति अजस्त्री नागेत्रि दिवेत्रि पृष्ठे नागश्च पृष्ठे दिवांसम् दधाति पञ्चोदरो ब्रह्मणे दीयमानो विश्वरूपाधेनुका मधुखाश्चेकाः एतद्वो ज्योतिःपितरस्तृतीयम् पञ्चोदरम् ब्रह्मणे जम् ददाति अजस्तमाम् शपहन्ति दूरमस्मिल्लोके शब्दधानेन दत्तः वीराणाम् सुकृताम् लोकमे सन्पञ्चोदरम् ब्रह्मणे जम् ददाति सव्याप्तिमभिलोकम् जनयितम् श्रीवोऽस्मभ्यम् प्रतिगृहीतोऽस्तु अजोह्याग्नेर्निष्टशोकाग्निप्रो विप्रस्य सहसो विपश्चित् इष्टम् ऊर्ध्वमभिर्वोर्ध्वम् वषट्कृतम् तद्देवाले दुषक्कल्पयन्तु अमोतम् वासो दद्याद्धिरण्यमभिदक्षिणाम् तथा लोकान् समाप्नोति ये दिव्याले च पार्थिवाः एतास्त्वाजोपयन्तु धारा सौम्या देवीर्घृतमिष्टा मधुश्च्युताः सभानपृथिवीम् नाकस्य पृष्ठेधि सप्तरश्मौ अजोऽस्य च सर्गोऽधित्वया लोकमङ्गीरः प्राजानन् तम् लोकम् पुण्यम् प्रज्ञेयम् येनासहस्रम् महतिनेनान्ये सर्ववेदसम् तेने मयि यज्ञम् नोऽस्मद्देवेषु गन्तवे अजः पक्व स्वर्गे लोके दधाति पञ्चौरनो निर्णेतिम् बाधमानः तेन लोकान् सूर्यवतो जलेम यम् ब्राह्मणे दधेयम् च विक्षुजा विप्रषर्वोदनानामजस्य सर्वम् तदग्ने सुकृतस्य लोके नेतान्नः सङ्गमनेपथीना अजो वा इदमङ्गे व्यक्रमदयो पृष्ठम् अन्तरिक्षम् मध्यम् दिशः पार्श्वे सर्वन्द्रो कुक्षि सत्यम् चत्तम् च चक्षुषे विश्वम् सत्यम् श्रद्धा प्राणो विराक्षिराः एष वा अपरिमितो यज्ञोरः पञ्चोदरः अपरिमितमेव यज्ञमाप्नोत्यपरिमितम् लोकमबन्धे योऽयम् पञ्चोदरम् दक्षिणा ज्योतिषम् ददाति नास्यास्थिर्भिन्नान्वज्ञोनिर्धरेत् सर्वमेनम् समादानेतमीनम् भवेधरेत् इदमीदमेवास्य रूपम् भवति देवीनम् सङ्गमयति इषम् महमूर्जमस्मै दुहेयोदम् पञ्चोदरम्
सोदरम् दक्षिणा ज्योतिषम् ददाति पञ्च रुक्मा पञ्च नवाः निवस्ता पञ्चाः स्मै कामदुःखाः भवन्ति योऽयम् पञ्चोदरम् दक्षिणा ज्योतिषम् ददाति पञ्च रुक्मा ज्योतिरस्मै भवन्ति मर्मवासांसि भवन्ति स्वर्गम् लोकमस्तुतेनोदम् पञ्चोदरम् दक्षिणा ज्योतिषम् ददाति यावोर्वम् पतिम् नीत्वा धान्यम् विन्दते वरम् पञ्चोदनम् च रामजम् ददातोरः समानलोको भवति पुनर्भुवापरः पतिः योऽयम् पञ्चोदरम् दक्षिणा ज्योतिषम् ददाति अनुपूर्ववत्साम् भेदुपरट्वाहपुरवर्गणम् वासोऽयन्यम् दत्त्वा तेनम् दिलिवमुत्तमा आत्मानम् पितरम् पुत्रम् पौत्रम् पितामहम् व्यायाञ्जनित्रीम् मातरम् ये त्रयास्तानुपह्वये यो वेदैताः घन्ना वर्तुम् वेद एष वेदैताः घोरा वर्तुर्यतः पञ्चोदरः निर्वात्रेयस्य भ्रातुर्यस्य श्रियम् दहति भवत्यात्मना योऽयम् पञ्चोदरम् दक्षिणा ज्योतिषम् ददाति यो वे कुर्वन् तन्ना वर्तुम् वेद कुर्वतीम् कुर्वते देवाप्रियस्य भ्रातृव्यस्य श्रियमादत्ते एष वे कुर्वन्नावर्तुर्यदः पञ्चोदरः देवाप्रियस्य भ्रातृव्यस्य श्रियम् दहति भवत्यात्मना योऽयम् पञ्चोदरम् दक्षिणा ज्योतिषम् ददाति यो वै संयन्तम् नामत्तम् वेद संयतीम् संयते देवाप्रियस्य भ्रातृव्यस्य श्रियमादत्ते एष वै संयन्नामर्तुर्यदः पञ्चोदरः देवाप्रियस्य भ्रातृव्यस्य श्रियम् दहति भवत्यात्मनः योऽयम् पञ्चोदरम् दक्षिणा ज्योतिषम् ददाति यो वै बिन्वन्तम् नामर्तुम् वेद पिन्वतीम् पिन्वतीमेवाप्रियस्य भ्रातृव्यस्य श्रियमादत्ते एष वै पिन्वन्नावर्तयदः पञ्चभूदरः देवाप्रियस्य भ्रातृव्यस्य श्रियम् दहति भवत्यात्मनः योऽयम् पञ्चभूदरम् दक्षिणा ज्योतिषम् ददाति यो वा उद्यन्तम् नावर्तम् वेद उद्यमेवाप्रियस्य भ्रातृव्यस्य श्रियमादत्ते एष वा उद्यन्नावर्तुर्यदः पञ्चभूदरः देवाप्रियस्य भ्रातृव्यस्य श्रियम् दहति भवत्यात्मनः योऽयम् पञ्चभूदरम् दक्षिणा ज्योतिषम् ददाति यो वाभिवर्णावर्तम् वेद अभिवन्देवाप्रियस्य भ्रातृव्यस्य श्रियमादत्ते एषाभिवोन्नावर्तयदः पञ्चभूदरः देवाप्रियस्य भ्रातृव्यस्य श्रियम् दहति भवत्यात्मनः योऽयम् पञ्चभूदरम् दक्षिणा ज्योतिषम् ददाति अजम् च सर्वादिहस्रम् मानसः सद्रीजे सान्तर्देशा प्रतिगृह्णन्तु तदेतम् तास्ते रक्षन्तु तवदुभ्यमेतम् ताभ्याज्यम् अनिरञ्जोमी